यत् इति अस्ति। तत्र पश्यतु उखा पात्रविशेषः इति उखा पात्रविशेषः इति पिठरं स्थाली उखा कुण्डम् इत्यमरः। अमरकोशे एते सर्वे किमस्ति एते सर्वे पर्यायवाची शब्दाः। स्थाली पिठरम् उखा कुण्डम् एते सर्वे शब्दाः समानार्थक शब्दाः। तर्हि उखायाम् उखापात्रविशेषः उखायां संस्कृतम् उखायां संस्कृतम् इत्यर्थे उख्यम् इति शब्दः। उखायां संस्कृतम् इत्यर्थे उख्यम् उख शब्दः उखा इति शब्दः उखा शब्दात् यत् प्रत्ययः तकारलोपे उख उखाया यस्यति च इति अकारलोपः उख या उख्य सुप्रत्यये अमादेशे पूर्वरूपे उख्यम् इति रूपम् उख्यम् उखायां संस्कृतम् इत्यर्थः। दध्नष्ठक् दध्नष्ठक् इति अग्रिमं सूत्रम्। दध्नः ठक् इति पदच्छेदः। दध्नष्ठक् दध्नः ठक् इति पदच्छेदः। संस्कृतं भक्षाः इति अनुवर्तते तत्र इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। तत्र एवमस्ति। सूत्रार्थं पश्यामः। सप्तम्यन्तात् दधि शब्दात् संस्कृतं भक्षाः इत्यर्थे ठक् स्यात् इत्यर्थः। एकवारं पुनः पश्यामः। सप्तम्यन्तात् दधि शब्दात् संस्कृतं भक्षा इत्यर्थे ठक् स्यात् इत्यर्थः। स्पष्टमस्ति। तत्र दधि अस्ति खलु। तत्र दध्नि संस्कृतम् दही भात इत्यादिकं वदति खलु। दध्नि संस्कृतम् इति किं दाधिकम् इति शब्दः। दही संस्कृतम् इत्यर्थे दधि संस्कृतम् इत्यर्थे किं भवति रूपं। तत्र दधि इति शब्दः दधि इति शब्दात् ठप् प्रत्ययः ठप् प्रत्ययस्य इक आदेशः। तर्हि अद्य मध्याह्ने भोजने किमस्ति इति पृच्छति तर्हि उत्तरं वक्तव्यम् अद्य दाधिकमस्ति दाधिकमस्ति इति वक्तव्यं। दाधिकम् इत्युक्ते दहि मध्ये यत् किमपि संस्कृतं तद् दाधिकं भवति। यदा दाधिकम् इति दधि इक यस्यति च इति इकारलोपः दध इक आदिवृद्धि तर्हि दाधिकम् इति भवति। किति च इति आदिवृद्धि प्रत्ययः आदिवृद्धि। दध्ना संस्कृतं दध्नि संस्कृतम् इति उभयमपि अस्ति। तत्र दध्ना संस्कृतमपि अस्ति दध्नि संस्कृतमपि अस्ति। उभयमपि दाधिकं भवति।
यदा तस्य भेदः कः इत्युक्ते यदा किमस्ति यदा किमपि अस्माभिः यदा किमपि उपसेचनं कृतम् इति चिन्तयतु किञ्चित् नारियल के चटनी वगैरह उपसेचनं कृतं तर्हि तस्य रुचिवर्धनार्थं तत्र किञ्चित् दधि तत्र स्थापितं तर्हि तद् भवति दध्ना संस्कृतम् इति भवति पूर्णं तत्र पाकः न कृतः केवलं किञ्चित् रुचिवर्धनाय योजितः तर्हि तद् दध्ना संस्कृतम् रूपद्वयमपि समानं दाधिकमेव अस्ति तत्र भेदः नास्ति परन्तु यदा कढ़ी इत्यादिकं भवन्तः वदन्ति अथवा पनीर भवति अथवा किं भवति श्रीखण्डादिकं भवति तत्सर्वं दध्नि संस्कृतं दाधिकमस्ति अर्थात् तत्र पूर्णं दधिरेव तत्र विषयः दध्नि संस्कृतमस्ति इति तत्र एवं दध्ना संस्कृतम् इत्यपि प्रयोगः अस्ति दध्नि संस्कृतम् इत्यपि प्रयोगः अस्ति उभयोरपि शब्दः तु समानमस्ति दाधिकम् इति तर्हि एतयोः एवं विग्रहवाक्ये किञ्चित् भेदः भवति इह दध्नि अधिकरणे संस्कारः लवणादिना भवति इत्यर्थः अग्रे उदश्वितोऽन्यतरस्याम् इति अग्रिमं सूत्रम् उदश्वितोऽन्यतरस्याम् इसु सूत्कान्तात् कः इति सूत्रद्वयमस्ति मिलित्वा प्रथमसूत्रानन्तरं द्वितीयसूत्रोत्तरम् उदाहरणं वदेत् उदश्वितः अन्यतरस्याम् इति अस्ति उदश्वितः उदश्वित् इति शब्दः उदश्वित् इति शब्दात् किं भवति विकल्पेन ठक् प्रत्ययः भवति ठक् अनुवर्तते संस्कृतं पक्षाः इति अनुवर्तते तत्र इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अधिकारः उदश्वित् इति अस्ति तत्र उदश्वित् उदगेन श्वयति श्वयति इत्यस्य अर्थः अस्ति वर्धते उदगेन श्वयति अथवा वर्धते इति उदश्वित् तत्र संस्कृतः इत्यर्थे उदश्विति संस्कृतः इत्यर्थे किं भवति उदश्वितः उदश्विति संस्कृतः इत्यर्थे ठक् प्रत्ययः स्यात् इत्यर्थः उदश्विति तत्र किमस्ति उदश्वित् इत्युक्ते तक्रम् उदश्वित् इत्युक्ते तक्रम् तत्र उदकेन वर्धते खलु दधि अस्ति दधि मध्ये जलं स्थापयति तेन किं भवति वर्धते तद्वर्धते तर्हि उदकेन श्वयति श्वयति इत्युक्ते वर्धते इत्यर्थे उदश्वित् उदश्वित् इत्युक्ते सामान्यतः तक्रम् इत्यर्थे उदश्वित् इति प्रयोगः भवति तक्रम् इत्यर्थे उदश्वित् इति प्रयोगः भवति तर्हि तत्र पश्यतु तस्मिन् अर्थे विकल्पेन उक्तविषये अर्थात् उदश्वितः इति उदश्विति संस्कृतम् इत्यर्थे उदश्वित् शब्दात् ठक् वा स्यात् इत्यर्थः वा स्यात् इत्यर्थः विकल्पेन स्यात् इत्यर्थः उदक शब्दात् श्वी किप् प्रत्ययान्तः शब्दः उदश्वि उदश्वित् तत्र तुकागमः अपि भवति
उदश्वित् इति शब्दस्य व्युत्पत्तिः भवति एव। उत उदकशब्दः श्वी क्विप् उदश्वी इति भवति। तत्र उदकशब्दस्य उद आदेशः भवति, तुकागमः अपि भवति। एवम् उदश्वित् इति। तस्य प्रक्रियापूर्णता निमित्तम् इतोपि एकं सूत्रम् आवश्यकं। तत् सूत्रमस्ति इसु सुक्तान्तात् कः। इसु सुक्तान्तात् कः। इसु सुक्तान्तात् कः इति सूत्रम्। इस अन्त, उसन्त, उक्किति प्रत्याहारः, उक्किति प्रत्याहारः, उ र ऋ, उ र ऋ इति इस इसन्त, उस उस्सन्त, उक्क अन्त, उक्कन्त इत्युक्ते प्रत्याहारान्त, उकारान्त ऋकारान्त लकारान्त, एवं तकारान्त तकारान्त। एतेभ्यः किं भवति? तत्रैव उक्तम् उतसि इसुसुत्कः इति। तत्र ठस्य स्थाने किं भवति? ठस्य ककारादेशः भवति। इस उस उक् त एतदन्तात् परस्य ठस्य कः स्यात् इति सूत्रार्थः। पश्यतु, इसन्त उसन्त उकन्त, उक प्रत्याहारः स्वीकरणीयः, उ र लृ, तदनन्तरं त, इसुसुक्, इसुसुक्तान्तात् इति उक्तं खलु। इसुसुक्ताः अन्ताः यस्य इति विग्रहः। इसुसुक्ताः अन्ताः यस्य सः। इसुसुक्ताः अन्ताः यस्य इति विग्रहः। इसुसुक्ताः ठस्य इति अनुवर्तते। ठस्य तर्हि तत्र सूत्रार्थः स्पष्टः। ठस्य किं भवति? इकः इत्यस्य अपवादमस्ति एतद् ठस्य इकः इति। अत्र इक न भवति, ठस्य स्थाने किं भवति? ककारः आदेशः भवति, इक न भवति। पूर्वं वयं ठस्य इकः इति वयं पठितवन्तः, ठस्य स्थाने इक आदेशः इति। तथा न भवति अत्र। अत्र किं भवति? ठस्य स्थाने क इति आदेशः एतेन सूत्रेण। ठस्य स्थाने क आदेशः। पश्यामः उदाहरणम्। उदकेन श्वयति वर्धते इति उदश्वित्। तत्र संस्कृतः औदश्वित्कः इति उदाहरणम् एकम्। प्रथममस्ति औदश्वित्कः। औदश्वित्कः, उदश्वित् इति शब्दः। उदश्विति संस्कृतम्। उदश्वित् शब्दात् ठप् प्रत्ययः, ठप् प्रत्ययस्य स्थाने ककारादेशः। तर्हि उदश्वित् क, उदश्वित् क, उदश्वित् क, उदश्वित् क, उदश्वित् क। आदिवृद्धि कित् अस्ति? आदिवृद्धि। तर्हि औदश्वित् क, औदश्वित् क, एवं औदश्वित्कः इति तत्र तस्य प्रयोगः। औदश्वित्कः।
यदि तत्र एतत् नास्ति चेत् किं भवति अर्थात् यदि पक्षे अण् प्रत्ययः भवति वैकल्पिकमस्ति एतत् वैकल्पिकमस्ति इति कृत्वा तेन कारणेन पक्षे अण् प्रत्ययः भवति चेत् औदश्वितः इति भवति औदश्विति औदश् उदश्वित् आ उदश्वित् आ आदिवृद्धि औदश्वित् आ औदश्विता सुप्रत्यय विसर्गे औदश्वितः औदश्वितः इसुसोः प्रतिपदोक्तयोः ग्रहणात् न इह इस उस इति प्रतिपदनिर्देशः सूत्रे अर्थात् एवमेवम् इस स्वीकृत्य उस स्वीकृत्य निर्देशः प्रतिपदोक्तयोः ग्रहणात् न इस्सन्द इस्स तदा उस्स प्रतिपदोक्त उणादिपठित प्रत्ययाः सन्ति इस्सन् इस्स अनन्तरम् उस् इति पाणिनीय प्रत्ययः न उणादि प्रत्ययः तेन किं करणीयम् इस् शब्दात् उस् शब्दात् प्रतिपदोक्त उणादिपठित प्रत्ययाः भवन्ति तेन किं भवति न इह इसुसोः इत्यत्र इसुसोः प्रतिपदोक्तयोः ग्रहणात् अर्थात इस उस को कैसे ग्रहण करना कथम ग्रहण कर्तव्यम् तत्र एवं ग्रहणं कर्तव्यं ते पाणिनीय प्रत्ययाः न उणादि पठित प्रत्ययाः सन्ति उणादि सूत्रैः पठित प्रत्ययः भवति तेन अत्र कुत्र आशिषाचरति इति आशिषिकः आशिषाचरति आशिषाचरति इति आशिषिकः चरति इति ठक् शासु धातोः क्विपि आशासः क्वौ इति उपधायाः इत्थम् आ उपसर्गपूर्वक शास धातु किप् आशिस् इति शब्दः आशिस् तर्हि आशिस् इति अभवत् तत्र वस्तुतः शास धातुः अस्ति शास धातोः आकारस्य एकं वार्तिकमस्ति आशासः क्वा उपधायाः इत्वं वाच्यम् इति एकं वार्तिकं किं वार्तिकमस्ति आशासः क्वा उपधायाः इत्वं वाच्यम् तर्हि शास इत्यस्य आकारस्य स्थाने इकारः आदेशः भवति तर्हि आशिस् इति भवति आशिस् तर्हि तत्र इस् दृश्यते इस् अस्ति परन्तु तद् इस् आशिस् मध्ये यद् इस् अस्ति तद् उणादि प्रत्ययः नास्ति आशिस् इत्यत्र शास धातु तत्र इत्थं वार्तिकेन अस्ति तेन कारणेन तत्र किं नास्ति दृश्यते इस् परन्तु तत् किं नास्ति उणादि पठितं नास्ति पाणिनीयम् अस्ति तेन कारणेन अत्र किं न भवति अत्र ठक् प्रत्ययः न भवति तर्हि आशिष ठक् तस्य इक आदेशः ठस्य इकः इति आशिष इक आशिषिक मूर्धन्यादेशे आशिषिक इति रूपं भवति आशिष इक आशिषाचरति आशिषाचरति इत्यस्य कः अर्थः यः आशीर्वादं दत्वा दत्वा यः चरति सः आशिषाचरति इति अर्थः तत्र आशिषाचरति आशीर्वादं दातुं यः भ्रमणं करोति सः जनान् आहूय आहूय आशीर्वादं करोति सः आशिषिकः
उषाचरति इति औशिकः। उषाचरति इति औशिकः। तत्रापि एवमेवमस्ति। उषाचरति इति किं भवति? औशिकः। तत्र किमस्ति? तत्र उस् दृश्यते, परन्तु तद् उस् किमर्थमस्ति? वसुधातु अस्ति। तत्र वसुधातु किप्पु प्रत्ययः सम्प्रसारणं भवति चेत् उष इति रूपं भवति। उस उस मूलतः वस्, तस्य पुनः वकारस्य सम्प्रसारणं भवति। सम्प्रसारणं भवति चेत् उस् भवति। तर्हि तत्र उस् दृश्यते चेदपि तदपि किं नास्ति? तदपि उणादि नास्ति। वसधातु वसधातु वसधातोः सम्प्रसारणे उस भवति। शसि वसि घसीनां च इति एकं सूत्रम्। शसि वसि घसीनां च इति सूत्रेण तत्र किं भवति? षत्वम्। उभयत्रापि पूर्वसूत्रेपि मूर्धन्यादेशः अस्ति। आशिषक आशिषिक, तत्रापि अनेन सूत्रेण मूर्धन्यादेशः षत्वम्। शासि वसि खसीनां च इति सूत्रेण तत्र किं भवति? षत्वं भवति। उभयत्र मनोरमायाम् अस्ति। मनोरमायां पश्यतु, प्रक्रिया दत्ता अस्ति। वसधातोः क्विपि सम्प्रसारणे उषेति तृतीयान्तम्। शासि वसि घसीनां च इति उभयत्र षत्वम्। आशिषि इत्यत्रापि षत्वम्, उष इत्यत्रापि षत्वम्। औशिकः एकं वार्तिकं तत्र अस्ति। दोष उपसंख्यानम् इति। दोर्भ्यां चरति इति दौष्ट्यः। दोषशब्दस्यापि उपसंख्यानं करणीयम्। अर्थात् कथं? दोषशब्दस्यापि उपसंख्यानं करणीयम्। दोषशब्दात् ठस्य कः स्यात्? दोष इति शब्दः, तस्मात् ठस्य कः स्यात्? दौष्कः इति रूपं भवति। दौष्कः। दोर्भ्यां तरति। दोर्भ्यां तरति इत्युक्ते हस्ताभ्यां तरति इत्यर्थः। दोर् शब्दस्य दोः इति शब्दः हस्तं, भुजं, भुजमित्यर्थे, भुजः। तर्हि दोष ठ, दोष ठ, दोष ठ, तस्य ककारादेशः अनेन वार्तिकेन। दोष ठ अनेन ककारादेशः। दोष क, आदिवृद्धि, ठक् इति तस्य आदिवृद्धि। तर्हि दौष का दौष्क, ठकारस्य ककारादेशः। दौष्क इति रूपं भवति। दौष्कः। सुप्रत्यये रुत्वे विसर्गे दौष्कः इति रूपं। दौष्कः इति। इतोपि संस्कृतं पक्षाः किञ्चित् सन्ति, इतोपि एकमस्ति, तद् वयं श्वः पश्यामः। इदानीं वयम् अत्र स्थगयामः।